अन्तरिक्षम् शीर्ष्णोऽद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदाचार चक्रप्रविद्वान् प्रतिशश्च दस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनागं महिमानसजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्यस्तम्भूत पृथिव्यैरसाश्च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः तमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां फलमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मं जनयन्तः देवा अग्रे ततः ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वशे श्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणा अहं मनिषाणा सर्वं मनिषाणा हरिः ओम् योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी